स्मारंगमा भोज्य शिक्षया जिन्मधाम आपो जनयथा जनः शिवाय गुरवे नमः नीरु चुटुगा भोज शिवाय गुरवे नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमण्डप उदोदशवे नमः नमस्ते अस्तु धन्मने बाहुव्यामुदते नमः यादैषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या जातवतया नो रुद्रमुदया याते रुद्र शिवा तनोरघोरा पापकाशिनी तजानस्तनुभाषन्तवया गिरिशं ताभिषाकशीः जामुशुङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे పంచామృతము అవి తీసుకొని ముందు పాలు తర్వాత పెరుగు వే నమః శివాయ నమః విష్ణవే నమః ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమండప ఉదోదశవే నమః నమస్తే అస్తు ధన్మనే బాహువ్యాముదతే నమః యాతైషు శివతమా శివం బభూవతే ధనుః శివాశరవ్యా జాతపతయా నోత్రముదయా యాతే రుద్ర శివాతమోరఘోరా పాపకాశినీ తయానస్తనువాచందమయాగిరి చండాభిజాకశీః यामुषंगिरिछन्दहस्ते विभरिशस्तवे शिवांगिरितदांगुरुमायगुं से पुरुषं जगतो शिवेन वचसात्वा गिरिशाच्छावदामसि यथा न सर्वविजगदजक्मगुं सुमनासतो अद्यवोदति वक्ता प्रथमो देव्यो विजगो अहीकुत्सर्वाण्यम्बयन् सर्वा च जातु धान्याः असोजस्ताम्रो अरुणतो मृत्सुमङ्गलः ये क्षेमागुं रुद्राविदो दिक्षु श्रुता सहस्रजो वै जागुम् एड इमहे असव्यो सर्पत्रीलग्रीवो विलोचितः उदयनं विश्वा भूतानि दृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाजतः त्राक्षाय मीडुषे अथोजे असदत्वानोऽहं देव्यो करन्नवः प्रमुञ्चदन्वनस्ममुभजोरात्रिजोज्यां याश्च ते अस्तैष वःपराता भगवो वप अवतत्यतरुद्भगुं सहस्राक्षसुते सुधे निषेद्य शल्यानामुखा शिवो न सुमना भवां विज्यन्दनकवत्तिनो विशल्योवानभागं मुदान् अनेजन्नस्ये च वा आभुरस्य निषङ्गतिः याते हेतन्मे धृष्टमास्ते बभूवते तनुः तजास्मां विश्वतस्मवयक्वजापरिभुजा नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय शिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे नान्ये दिशान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिन्दराजत्विषीमते पथीनां पतये नमो नमो बभृशाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीत्रे पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्रास्तपतये वृक्षाणां पतजे नमो नमो मंत्रणे वारिजाय कक्षानां पतजे नमो नमो भवन्तजे वारिवस्कृताय औषधीनां पतजे नमो नमः चैर्घोजाजात्क्रन्दयते पत्तीनां पतजे नमो नमः कृत्स्नवीताय धावते सत्वनां पतजे नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतजे नमो नमः ककुभाय निषङ्गिने स्तेनानां पतजे नमो नमो निषङ्गिन एषु धीमते तस्कराणां पतजे नमो नमो वञ्जते परिवञ्जते स्थायूणां पतजे नमो नमो निजैर्वे परिचराचारण्यानां पतजे नमो नमः श्रुकाविभ्यो जिघागुं सभ्यो मिष्टनां पतजे नमो नमः शिवभ्यो नक्तञ्जरभ्यः प्रकुन्दानां पतजे नमो नमः त्रिधने गिरिजराय कुरुञ्जानां पतजे नमो नमः इषुमभ्यो दन्वाविभ्यश्च वो नमो नमः आदन्मानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदित्यभ्यो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः सृजानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमः सभाभ्यश्च वापदिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शिर्वाय च पशुपतये च नमो नीलग्रीवाय च द्युतिकण्ठाय च नमः कपत्तिने संयुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मेधुष्टमाय च तेजुमते च नमो क्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेजाय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो नगन्याय च पुत्र्याय च नमः सोभ्याय च
प्रतिसर्याज जनमो जाम्याज वभिन्ददे जनमो वर्मिने च वरोथिने जनमो बिल्विने च कवचिने जनम श्रुताज श्रुतसेनाज जनमो तुम तुभ्याज च हरण्याज जनमो धृष्णवे च प्रमुषाज जनमो दूताज च प्रहिताज जनमो निषङ्गिने चेतुतिमते धर्म सुधन्वने धर्मसृज्याद धमत्याद धर्मकाट्याद धनीत्याद धर्मसूत्याद सरस्याद धर्मो नाट्याद द्वेषन्ताद धर्मकूप्याद जाप्याद धर्मो वश्याद वर्ष्याद धर्मो मेघ्याद विद्युत्याद धर्म इत्रियाद तप्याद धर्मो वात्याद धरेष्म्याद धर्मो वास्तव्याद वास्तु बादद ओम हर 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 अंत्रे दहनीयते धर्मो वृक्षेभ्यो हरिकेतेभ्यो नमस्तारा नमः शंभवे मजो भवे नमः शंकराज नमस्कराज नमः शिवाज शिवतराज नमस्तीर्थ्याज नमस्तीर्थ्याज कूल्याज नमः पार्याज वार्याज नमः प्रतरणाज चोत्तरणाज नमः आचार्याज प्राज्ञाज त्रिवेश्याज नमः पागुंसव्याज रजस्याज नमः शुष्याज हरित्याज नमो लोप्याज तोलप्याज नमः ऊर्व्याज सूर्व्याज नमः पर्ण्याज पर्णछद्याज नमो बगुरमानाज भिघ्नदे नमः आख्यदे प्रख्यदे नमो वक्किरिकेभ्यो देवानागुं मृतजेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आविवत्केभ्यः द्रावेन्धदस्पदे दरिद्रन्नीललोजिताम् एषां पुरुषाणाम् एषां पशूनामावेर्मारोमोदेशाङ्गिञ्जनामवतो याते रुद्रशिवातनो शिवा विश्वाः वेदति शिवा रुद्रस्य वेदति तजानो मृडदीपदे इमागुं रुद्राज तपदे कपत्ने क्षयद्वीराज प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विष्णं मुष्टं ग्रामे अस्मिन्ननादुरं मृडानो रुद्रोतनो मयस्कुधे आकोट्यने मृडानो रुद्रोतनो मयस्कुधे क्षयद्वीराज नमसा विधेमते यच्छन्दजोस्तमनुराज देविता ततस्याम तव रुद्रप्रणीतो मानो महान्तमुदमानो अर्पकं मानुक्षन्त उदमानक्षितं मानोपदे पितरं मोदमातरं प्रियमानः तनुवो रुद्ररीरिजः मानस्तोकेतनये मान आजुषमानो गोषुमानोश्वेश्वरीरिजः वीरान् मानोद्रभावितोपधीर विश्वन्नुर्वसाविधेमते आरात्ते गोग्नुदपूर्यज्ञे क्षयद्वीराज सुम्नमस्मेते अस्तो रक्षादनोति देव प्रोक्षदार सर्वजच्छद्विवरः सुहे श्रुतङ्गत्ततदय्यवानं मृगन्न भीमवृतः तुमुग्रम् मृडाचरित्रे रुद्रस्तवानोऽन्यन्ते अस्मिन् भवन्तु सेनाः परिणो रुद्रस्य हेतुर्वृत्तुवृत्त्वेतस्य दुर्मतिरघाजो साधामीशानो भगवः प्राचीनां काकुति सहस्रां सहस्रजोजे रुद्राजिभूम्याः ते दागुं सहस्रजोजने धर्मान् धर्मधे अस्मन्महत्यर्नवेन्दरक्षेपवादि नीलग्रीवाच्युतिगन्धाः सर्वादाख्यमाचराः नीलग्रीवाच्युतिगन्धाधिपगुं रुद्रापशिरिताः ये वृक्षेषु तस्मन्द्रानीलग्रीवाविलोदिताः ये भूतानामधिपतयो विकासकपत्तिनः ये अन्येषु विद्यन्ते पात्रेषु भूतोजनानो ये पथाम्बति रक्षय ऐलवृदायव्योधाः ये तीर्थानि प्रजनन्तु युगावन्तो निसंज्ञिनः यजेतावन्तश्च पूजानम्बासौ वर्षविषभक्तेभ्यो दशप्राशेर्दश दक्षिणाः तथ प्रदेशेर्दजोदेशेर्दजोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेजन् विष्मोजश्च नो द्वेष्टितं भोजं भेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकवन्दना मृत्योर्मुक्षी यमामृतादयो रुद्रोऽग्नं व्याप्स्याः ओषधीजयो रुद्रो विश्वा भुवना विवेद तस्मै रुद्राय नमोऽस्तु एते सहस्रमयिदम्बा मृत्योमत्याय हन्तवे तां यज्ञस्य माजजाच्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येन आप्याजस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो सर्वापमृत्युर्नश्यतो आयुर्वर्धतां दीर्घमायुः इडा देवहोर्मनुर्यज्ञैर्बृहस्पतिरुक्तामदानि मनुष्येभ्यस्तं मा देवा अवन्तु शोभाजै पितरो न वदन्तु ॐ शान्ति शान्ति शान्तिः तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरसुरः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातु वेदजं चन्नो अश्वद्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः
दावार्च महिमा अधोज्यायागुच्चपूरुजः पादो अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदैत्पुरुजः पादो अस्य भवात् पुनः ततो विश्वं जक्रामदो साधनानि शने अभि तस्माद् विराटजाजितां विराजो अधिपूरुषः स जातो अच्यरिच्यतां पश्चात् भूमिमतो पुरः जत्पुरुषेण हविषा देवाजिज्ञमतन्मतां वाजजन्तां साध्यार्षजस्तजे स्वा जिज्ञासर्वोदः संभृतं वशदाज्यं पशोक्तक्रिवाजुब्जानो आरण्यान् ग्राम्यात्तजे स्वा जिज्ञासर्वोदः वृद्धस्समाजग्रे छन्दागुं चिदग्रे तस्मादो श्रोत्रादो तथा लोकागम कल्पयन् वेदाहमेतं वृषं महान्तो आदित्यवर्णन्तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा वेवदञ्जदास्ते धाता परस्ताजबुधाजः नान्यः पन्थाय नाज विद्यते यज्ञेन यज्ञमजन्त देवाः तानि धर्माणि प्रथमान्यदन् ते अनागम महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् लक्ष्मीं क्षीरविभवद्ब्रह्मेन्द्र गंगाधरां स्वां त्रैलोक्य कुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीं मोक्षलक्ष्मीं जयलक्ष्मीं सरस्वतीं श्रीर्लक्ष्मीर्वलक्ष्मीं च प्रसन्नामपसर्वदा पराङ्कुशो बाजमपीतमुद्राङ्गरेर्वहन्तीं कमला सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रभुत्यै भद्रायै नियताः प्रणतास्फुरुताम् ओम शुद्ध लक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मी प्रसन्ना मम सर्वदा इक्षुशालिवदस्य राज्ये पारिजातपरिशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गभयोधरान्विताम् इन्दीवराक्षी नवचारि मञ्जरीं सुगन्धधानां शरणं भजामहे सक्तुमिवतित उना पुनन्तो यत्र धीरा मनसा वाचवकृता अत्र सखाज सख्यानि जायते भद्रीजान् लक्ष्मीर्निहितादिवाची प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती दीनाववित्रियवतु गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्त्वमां भवोद्भवाय नमः। वामदेवश्रेष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतं दमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो। బయట పెట్టించాను అన్నీ అలానే ఉన్నాయి. పుష్పినీ బృహస్పతి ప్రదోదాస్తానో మంచంత్మగుంహసః రమా సత్యనారాయణ స్వామి దేవత పార్థివలింగ స్వామి దేవత ఉమామహేశ్వర స్వామి దేవతాభ్యో నమో నమః. ఫలోదక స్నానం సమర్పయామి.